गिरित्रताङ्गुरुमाहिर्गोसे जगता शिवेन पदसात्वा गिरिशाच्छापदामसि दधाना जगदक्ष्मतो सुमना सदाध्यभूषदधिवक्ता प्रथमो दैव्यो अहिंसदर्वाञ्जम् भयम् सर्वाय जातु धान्यो धराचि असौजस्ताम्रो अरुणौ तव भ्रो सुमङ्गला देशैनको रुद्रा अभितो दिक्षुषिताः वैखाग्गुहेडयि महे असौजो वदर्पति नीलग्रीवो विलोहिताः उतैनाङ्गोपा अदृशन् अदृशन् जासदृष्टो मृडयातिना नमोऽस्तु नीलग्रीवाय सहस्राक्षाय ऋगे अथोजे अस्य सद्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनसमुभयो राज्ञो जाश्यते हस्तैकवः पराता भगवो पपा विजयम् धनुः कवर्दिनो उता अनेशन्नस्य जायिकव आपुरुष निकाङ्गते जाते हेतिर्मेधुतमस्य धनुः तयास्मान् विश्वतस्त्वमैक्मया परिभुजा परिते धन्वनो अथो जयकुतिस्तवारे अस्मन्निधे हितम् मा अवदत्य धनुत्वको सहस्राक्षसते खुदे निषेच मुखा शिवो न सुमना भवा नमसायुधाया नागताय धृष्णवे उभाभ्याम् उदते नमो बाहुभ्याम् वने मानो महान्तमुत मानो अर्भकम् मानौ क्षन्तमुत मानौ क्षित मानो बधीः पितरम् मोत मातरम् मानः प्रियास्तन्वो मानस्तोके तनये मान आयुभिमानो गोभुमानो अश्वे भुरीरिखा मानो भीरानुद्रभामिनो बधीरे हविग्मन्त सदमित्वा हवामहे नमो हिरण्यवाहवे हिताञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् नमो नमः शक्पिञ्जराय त्वखीमते पथीनाम् पतये नमो नमो हरिकेशायो पिनेपुटानाम् पतये नमो नमो ववृषाय व्याधिनेन्नानाम् पतये नमो नमो भवस्य हेत्यै पतये नमो नमो रुद्राय दतायिने क्षेत्राणाम् पतये नमो नमः सूताय हन्ते वनानाम् पतये नमो रोहिताय सवतये वृक्षाणाम् पतये नमो नमो भुवन्ताय पारिवस्कृताय उषधीनाम् पतये नमो नमो पाणिजाय गच्छानाम् पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पतीनाम् पतये नमो नमः कृष्णाय दया धावते पतये नमो नमः सहमानाय व्याधिनीनाम् पतये नमो नमो निघङ्ग गुहायस्तेनानाम् पतये नमो नमो निषेदवे परिचरायारण्यानाम् पतये नमो नमो सते स्थायूनाम् पतये नमो नमो निखण्डिनाय बुद्धिमते तस्कराणाम् पतये नमो श्रेकायिभ्यो जिघाकुशभ्यो मुष्टताम् पतये नमो नमो श्रीमद्भ्यो नक्काञ्जलभ्यो विकृन्तान् पतये नमः नमः उष्णीघिणे गिरिधराय कुलुञ्चानाम् पतये नमः कुमद्भ्यो धन्वाय वैष्णवो नमो नमः आतन्वाने प्रतिदधाने वैष्णवो नमो नमः आयच्छद्भ्यो सद्वैष्णवो नमो नमो विश्रेदभ्यो विजयद्वैष्णवो नमः स्वपद्भ्यो जागृद्वैष्णवो नमो नमः शयानेभ्यः आसि वैष्णवो नमो नमः सिद्धभ्यो धावद्वैष्णवो नमो नमः सभाभ्यः सभापति वैष्णवो नमो नमो श्वेभ्यो स्वपति वैष्णवो आभ्यादिनीभ्यो विविध्यन्ति वैष्णवो नमो नमो गणा विसृगोहति वैष्णवो नमो भ्यो गणपति वैष्णवो नमो नमो भ्रातेभ्यो भ्रातपति वैष्णवो नमो नमो वृषेभ्यो वृषपति वैष्णवो नमो नमो तेभ्यो विश्वरूपे वैष्णवो नमो नमः सेनाभ्यः सेनानि वैष्णवो नमो नमो रथिभ्यो वैष्णवो नमो नमः क्षत्रिभ्यः सङ्ग्रहेत्र वैष्णवो नमो नमो महद्भ्यो अर्भके वैष्णवो नमः नमस्कृभ्यो वैष्णवो नमो नमः कुलालेभ्यः कर्मारे वैष्णवो नमो नमो निघादेभ्यः पुञ्जिष्ठे स्वनिभ्यो मृगाय वैष्णवो नमो नमः स्वभ्यः स्वपति वैष्णवो नमो नमो भवाय च नमः सर्पाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपटिने च यशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च दिव्यविष्टा मेढुटमाय च घुमते च नमो ह्रस्वाय च पामनाय च नमो बृहते च परखीयसे च नमो वृद्धा हृदे च नमो ग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्राय च शीघ्राय
ऊर्म्याय च वसन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय ऊर्वजाय च परजाय च नमो मध्यमाय च मगल्भाय च नमो जघन्याय च बुध्न्याय च नमः सोप्याय च प्रति च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमो उर्वजाय हल्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय आशुगेणाय च सुरथाय च नमः शूराय च वभेदिने च नमो विल्मिने वर्मिणे च परोधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृषभे च नमो निघ